गुहां प्रविष्टे सुग्रीवे विमुक्ते गगने गणैः वर्षरात्रोषितो रामः कामशोकाभिपीडितः। गुहां प्रविष्टे सुग्रीवे विमुक्ते गगने गणैः वर्षरात्रोषितो रामः कामशोकाभिपीडितः। पाण्डरं गगनं दृष्ट्वा विमलं चन्द्रमण्डलं शारदीं रजनीं चैव दृष्ट्वा ज्योत्स्नानुलेपनम् कामवृत्तं च सुग्रीवं नष्टां च जनकात्मजां बुद्ध्वा कालमतीतं च मुमोह परमातुरः। स तु संज्ञामुपागम्य मुहूर्तान् मतिमान् पुनः मनस्तामपि वैदेकीं चिन्तयामास राघवः। आसीनः पर्वतस्याग्रे हेमधातुभूषिते शारदं गगनं दृष्ट्वा जगाम मनसा प्रियाम्। दृष्ट्वा च विमलं व्योमां गतविद्युद्बलाहकं सारसारवसङ्गुष्ठं बिल्लापार्तया गिराम्। सारसारावसन्नादैः सारसारावनादिनीया आष्ट्रमे रमते बालां साध्यमे रमते कथम्। पुष्पितां चासनान् दृष्ट्वा काञ्चनानिव निर्मलान् कथं सा रमते बाला पश्यन्ति मामपश्यति। या पुरा कलहंसानां स्वरेण कलभाषिणी बुध्यते चारु सर्वाङ्गी साध्यमे बुध्यते कथम्। निष्पनं चक्रवाकाणां निशम्य सहचारिणां पुण्डरीकविशालाक्षी कथमेषा भविष्यति। सरांसि सरितो वापीः काननानि वनानि च तां विना मृगशावाक्षीं चरन्नाद्या सुखं लभे। अपि तां मद्वियोगाच्च सौकुमार्याच्च भामिनीं सुदूरं पीडयेत् कामः शरद्गुणनिरन्तरः। एवमादिनरश्रेष्ठो विललापनृपात्मजः विहङ्गवसारङ्गः सलिलं त्रिदशेश्वरात्। ततश्चञ्चोर्यरम्येषो फलार्थी गिरिसानुषो ददर्श पर्यपावृत्तो लक्ष्मीवान् लक्ष्मणोऽग्रजम्। तञ्चिन्तयादुत्सहाय विपरीतं विसंयमेकं विजने मनस्वी भातुर्विषादात् परितापदीनः समीक्ष्य सौमित्रिर्वाच रामम्। किमार्यकामस्य वशङ्गतेन किमात्मपौरस्य पराभवेन अयं ह्रिया संह्रियते समाधिः किमत्र योगेन निवर्तते नाम। क्रियाभियोगं मनसः प्रसादं समाधियोगानुगतं च कालं सहाय सामर्थ्यम् अधीनसत्त्वं स्वकर्महेतुं च कुरुष्व हेतुम्। न जानकी मानव वंशनाथा त्वया सनाथा सुलभा परेण न चाग्निचूडां ज्वलितामुपेत्य न दह्यते वीरवरार्क कश्चित्। स लक्ष्मणमप्रदृश्यं स्वभावजं वाक्यमुवाच रामः। हितं च पत्यं च नयप्रसक्तं ससामधर्मार्थसमाहितं च निःसंशयं कार्यमवेक्षितव्यं क्रियाविशेषोऽनुवर्तितव्यः। ननु प्रवृत्तस्य दुरासदस्य कुमारकार्यस्य फलं न चिन्त्यम्। अतः पद्मपलाशाक्षीं
मैथिलीं मनुचिन्तयन् उवाच लक्ष्मणं रामो मुखेन परिशुष्यतो तर्पयित्वा सहस्राक्षः सलिलेन वसुन्धरां निर्वर्तयित्वा सस्यानि कृतकर्माभ्यवस्थितः स्निग्धगम्भीरनिर्घोषाः शैलद्रुमपुरोगमाः विसृज्य सलिलं मेघाः परिश्रान्ता नृपात्मजाम् नीलोत्पलदलश्यामाः शामीकृत्वा दिशो दशां विमधा इव भातङ्गाः शान्तवेगाः पयोदराः जलगर्भा महावेगाः कुटजार्जुनगन्धिनः चरित्वा विरताः सौम्यां वृष्टिवाताः समुद्यताः घनानां वारणानां च मयूराणां च लक्ष्मणां नादप्रस्रवणानां च प्रशान्तः सहसानघाम् अभिवृष्टा महामेघै निर्मलाश्चित्रसानवः अनुलिप्ता इवा भान्ते गिरयश्चन्द्ररश्मिभिः शाखासु सप्तच्छदपादपानां प्रभासु तारार्कदिशाकराणां लीलासु चैवोत्तमवारणानां श्रियं विभज्य अद्य शरत्प्रवृत्ताम् सम्प्रत्यनेकाश्रयचित्रशोभां लक्ष्मीशरत्कालगुणोपनीतां सूर्याग्रहस्तप्रतिबोधितेषु पद्माकरेष्वप्यधिकं विभाति सप्तच्छदानां कुसुमोपगन्धी षट्पादवृन्दैरनुगीयमानः मत्तद्विपानां पवनोऽनुसारी दर्पं वनेष्वभ्यधिकं करोति अभ्यागतैश्चारुविशालपक्षैः स्मरप्रियैः पद्मरजोवकीर्णैः महानदीनां पुलिनोपयातैः क्रीडन्ति हंसाः सचक्रवाकैः मदप्रगल्पेषु च वारणेषु गवां समूहेषु च दर्पितेषु प्रसन्नतो यासु च निम्नगासु विभाति लक्ष्मी बहुधा विभक्ता नभःसमीक्षाम्बुधरैर्विमुक्तं विमुक्तबर्खाभरणावनेषु प्रिया स्वसक्ता विनिवृत्तशोभा गतोत्सवाद्यानपरामयूराः मनोज्ञगन्धैः प्रियकैरनल्पैः पुष्पातिभारावनताग्रशाकैः सुवर्णगौरैर्नयनाभिरामैः उद्योतितानीव वनान्तराणि प्रियान्वितानां नलिनीप्रियाणां वनेरतानां कुसुमोद्धतानां मदोत्कटानां मदलालसानां गजोत्तमानां गतयोद्यमन्दाः व्यभ्रं नभः शस्त्रविदौतवर्णं कृशप्रवाहाणि नदीजलानि कक्लारशीताः पवनाः प्रभान्ति तमो विमुक्ताश्च दिशप्रकाशाः सूर्यातपक्रामण नष्टपङ्खां भूमिश्चिरोद्घाटितसान्द्ररेणुः अन्योन्यवैरेण समायुतानाम् उद्योगकालोद्यनराधिपानां शरद्गुणाप्यायितरूपशोभाः प्रहर्षिताः पांसु समुक्षिताङ्गाः मदोत्कटाः सम्प्रति युद्धलुब्धा वृषागवां मध्यगता नदन्ति समन्मतास्तीव्रतरानुभागाः
कुलान्विता मन्दगतिं करिण्यः मदान्वितः सम्परिवार्य यान्तं वनेषु भर्तारमनुप्रयान्ति त्यक्त्वा वराण्यात्मविभूषणानि बर्काणि तीरोपगता नदीनां निर्बध्यमाना इव सौरसौगैः प्रयान्ति दीना विमदा मयूराः वित्रात्यकारण्डवचक्रवाकान् महारवैर्भिन्नकटा गजेन्द्राः सरस्सुबद्धाम्बुजभूषणेषु विक्षोभ्य विक्षोभ्य जलं पिबन्ति व्यपेतपङ्कासु बालुकासु प्रसन्नतोयासु सगोकुलासु ससारसारावविनादितासु नदीषु हृष्टानि पतन्ति हंसोः नदीवनप्रस्रवणोदकानाम् अतिप्रवृद्धानिलबर्किणानां प्लवङ्गमानाञ्च गतोत्सवानां द्रुतं रवाः सम्प्रति सम्प्रनष्टाः अनेकवर्णाः सुविनष्टकाया नवोदितेष्वम्बुधरेषु नष्टाः क्षुधार्दिता घोरविषाविलेभ्य शिरोषिता विप्रसरन्ति सर्पाः चञ्चन्द्रकरस्पर्शा हर्षोन्मेलिततारकाम् अहो रागवती सन्ध्या जहति स्वयमम्बरम् दर्शयन्ति शरन्नद्यः पुलिनानि शनैः शनैः नवसङ्गमसव्रीडा जगनानीव घोषितः रात्रिशशाङ्कोदितसौम्यवक्रां तारागणोन्मीलितचारुनेत्रां ज्योत्स्नांशुकप्रावरणा विभाति नारीव शुक्लांशुकसंवृताङ्गी विपक्षशालिप्रसवानि भुक्त्वा प्रहर्षिता सारसचारुपङ्क्तिः नभःसमाक्रामति शीघ्रवेगां वातावधूताग्रतिते मालाम् सुप्तैकहंसं कुमुदैरुपेतं महाहृदस्थं सलिलं विभाति घनैर्विमुक्तं निशिपूर्णचन्द्रं तारागणाकीर्णमिवान्तरिक्षम् प्रकीर्णहंसाकुलमेखलानां प्रबुद्धपद्मोत्पलमालिनीनां वाप्युत्तमानाम् अधिकाद्यलक्ष्मी वराङ्गनानामिव भूषितानां वेणुस्पनव्यञ्जिततूर्यमेष्ट्रः प्रत्यूषकालानिलसम्प्रवृद्धः सम्मूर्च्छितो गह्वरगोवृषाणाम् अन्योन्यमापूरयतीव शब्दः नवैर्नदीनां कुसुमप्रसासैः व्याधूयमानैः मृदुमारुतेनां दोतामलक्षौमपटप्रकाशैः कूलानिकाशैरुपशोभितानि वनप्रचण्डा मधुपानशौण्डाः प्रियान्विताः षट्चरणाः प्रहृष्टाः वनेषु मत्ताः पवनानुयात्रां कुर्वन्ति पद्मासनरेणुगौराः जलं प्रसन्नं कुमुदं प्रहासं कौञ्चस्वनः शालिवनं विपक्वं मृदुश्च वायुर्व्यमलश्च चन्द्रः शंसन्ति वर्षव्यपनीतकालम् मीनोपसन्दर्शितमेखलानां नदीवधूनां गतयोद्यमन्दाः कान्तोपभुक्तालसगामिनीनां प्रभातकालेष्विव कामिनीनां सचक्रवाकानि सचैवलानि काशैर्दुकोलैरिव संवृतानि सपत्रलेखानि सरोचनानि वधूमुखानीव नदीमुखानि
प्रफुल्लबाणासनचित्रितेषु प्रहृष्टषट्पादनिकूजितेषु गृहीतचापोद्यतचण्डदण्डः प्रचण्डचारोद्यवनेषु कामः लोकं सवृष्ट्या परितोषयित्वा नदीस्तटाकानि च पूरयित्वा निष्पन्नसस्यां वसुधां च कृत्वा त्यक्त्वा नभस्तोयधराः प्रनष्टोऽहम् प्रसन्नसलिलाः सौम्यां कुरुरीभिर्विनादिताः चक्रवाकगणाकीर्णां विभान्ति सलिलाशयाः असनाः सप्तपर्णाश्च कोविदाराश्च पुष्पिताः दृश्यन्ते बन्धुजीवाश्च श्यामाश्च गिरिसानुषो हंससारसचक्राह्वैः कुरुरैश्च समन्ततः पुलिलान्यवकीर्णानि नदीनां पश्य लक्ष्मणाम् अन्योन्यं बद्धवैराणां जिगीषूणान् नृपात्मजाम् उद्योगसमयः सौम्यां पार्थिवानाम् उपस्थितः इयं सा प्रथमा यात्रा पार्थिवानां नृपात्मजां न च पश्यामि सुग्रीवाम् उद्योगं वा तथाविधम् 4 वार्षिका मासां गता वर्षशतोपमाः मम शोकाभिभूतस्य सौम्यसीतामपश्यतः चक्रवाकीव भर्तारं पृष्ठतोऽनुगतावनं विषमं दण्डकारण्यम् उद्यानमिव चाङ्गना प्रियाविहीने दुःखार्ते हृतराज्ये विवासिते कृपान्न कुरुते राजा सुग्रीवो मयि लक्ष्मणा अनाथो हृतराज्योऽयं रावणेन च दर्शितः दीनो दूरगृहः कामी मां चैव शरणं गतः इत्येतैः कारुणैः सौम्यां सुग्रीवस्य दुरात्मनः अहं वानरराजस्य परिभूतः परन्तपाम् सकालं परिसङ्ख्यायां सीतायाः परिमार्गणे कृतार्थः समयं कृत्वा दुर्मतिर्नावबुध्यते स किष्किन्धां प्रविश्य त्वं ब्रूहि वानरपुङ्गवं मूर्खं ग्राम्यसुखे सक्तं सुग्रीवं वचनान्मम अर्थिनामुपपन्नानां पूर्वं चाप्युपकारिणाम् आशां संश्रुत्य यो हन्ते स लोके पुरुषोधमः शुभं वा यदि वा पापं यो हि वाक्यमुदीरितं सत्येन परिगृह्णाति स वीरः पुरुषोत्तमः कृतार्थाख्यकृतार्थानां मित्राणां न भवन्ति मे तान् वृतानपि गव्यादाहं कृतज्ञान्नोपभुञ्जते नूनं काञ्चन पृष्ठस्य वृकृष्टस्य मयारणे द्रष्टुमिच्छति तापस्य रूपं विद्युद्गणोपमम् घोरं चातलनिर्घोषं क्रुद्धस्य मम संयुगे निर्घोषमिव वज्रस्य पुनः संश्रोतुमिच्छति काममेवं गतेऽप्यस्य परिज्ञाते पराक्रमे त्वत्सहायस्य मे वीरां न चिन्ता स्यान्नृपात्मजाम् यदर्थमयमारम्भः कृतः परपुरञ्जयां समयं नाभिजानाते कृतार्थः प्लवगेश्वरः वर्षाः समयकालन्तो
प्रतिज्ञाय हरीश्वरः व्यतीतान् चतुरो मासान् विहरान्नावबुध्यते सामात्यपरिषत् क्रीडन् पानमेवोपसेवते शोकदीनेषु नास्मासु सुग्रीवः कुरुते दयाम् उच्यतां गच्छ सुग्रीवां त्वया वत्स महाबलां मम रोषस्य यद्रूपं ब्रूयाश्चैनमिदं वचः न च संकुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीवां मा वालिपथमन्वगोऽहम् एकवेवर्णे वाली शरेण निहतो मयां त्वां तु तस्यादतिक्रान्तं हनिष्यामि सबान्धवम् तदेवं विहते कार्ये यद्धितं पुरुषर्षभां तत्तद्ब्रूहि नरश्रेष्ठां त्वरकालव्यतिक्रमः कुरुष्व सत्यं मयि वानरेश्वरां प्रतिश्रुतं धर्ममवेक्ष शाश्वतं मा वालिनं प्रेत्य गतोऽयमक्षयं त्वमद्य पश्येन्मम योजितैः शरैः सपूर्वजं तीव्रविवृद्धकोपं लालप्यमानं प्रसमीक्ष दीनं चकार विभ्रामतिमुग्रतेजां हरीश्वरे मानववंशनाथः सपूर्वजं तीव्रविवृद्धकोपं बालाप्यमानं प्रसमीक्ष्य दीनं चकार तीव्रामतिमुग्रतेजां हरीश्वरे मानववंशनाथः इति श्रीमद् रामायणे किष्किन्धाकाण्डे 30 सर्गः श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।